ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र सन्धिप्रकरणे भवामः। सन्धिप्रकरणे अपि सन्धिप्रकरणस्यापि अवान्तरभेदः प्रथमः भेदः अच्सन्धिप्रकरणम् इति भवति। गतपाठे अस्माभिः तत्र कः नाम सन्धिः इति विषयः ज्ञातः। सन्धिभेदाः कति सन्ति इति दृष्टं। पञ्चविधः नाम प्राधान्येन त्रिविधः सन्धिः। तत्र भेदोपभेदान् अपि परिगणय्य पञ्चभेदाः भवन्ति इति क्रमशः ते भेदाः अपि दृष्टाः। ततश्च तत्र अच्सन्धिप्रकरणम् इत्यत्र अच्सन्धि इति यः प्रयोगः कृतः अस्ति तस्य प्रयोगस्य साधुत्वविषये चर्चा कृता। तत्र कश्चन विशेषः श्रुतः, कश्चन अग्रे श्रोष्यते। इकः स्थाने यण् स्यात् अचि संहितायां विषये इत्यत्र संहितायाम् इति अधिकारपूर्वकं वयम् एतादृशं सूत्रार्थं प्राप्नुमः इति तत्र सूत्राक्षरानुसारी सूत्रार्थः अपि अस्माभिः दृष्टः, यश्च ग्रन्थे कृतः एव वर्तते। तत्र प्रकारान्तरेण अपि सूत्रार्थः सम्भवति। नाम अचि इत्यादि सप्तम्यन्तार्थे अकारादौ उच्चारिते सति सामीप्यसम्बन्धेन विद्यमानस्य पूर्वस्य कार्यं स्यात् इत्यपि अर्थः तत्र सम्भवति। स च अर्थः तत्र कदा इति चेत् यदा संहितायाम् इति अधिकारः अत्र न स्वीक्रियेत। तत्र भाष्ये कश्चन पक्षः अस्माभिः पठितः। नाम भाष्यकारेण तत्र संहितायाम् इति यः अधिकारः, तस्य अधिकारस्य सर्वात्मना प्रत्याख्यानमेव कृतं वर्तते, तस्य अपेक्षा नास्ति। कुतः? यतः संहितायां गम्यमानायाम् इकः स्थाने यण् स्यात् एवं खलु अचिपरतः इति योऽयम् अर्थः अपेक्षितः। नाम एतम् अर्थं प्राप्तुं योऽयं संहितायाम् इति अधिकारः कृतः, सः तु संहितार्थः तत्र प्रकारान्तरेणापि सम्भवति। तत्र च प्रकारान्तरं तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यत्र तस्मिन् इत्यत्र या सप्तमी अस्ति सा सप्तमी अधिकरणसप्तमी अस्ति। परन्तु कीदृश अधिकरणसप्तमी इति चेत् तत्र सामीप्य नाम औपश्लेषिकाधिकरणे सा सप्तमी वर्तते। यद्यपि सतिसप्तमी एव, परन्तु सतिसप्तम्यामपि तत्र अन्यः भेदः अपि तत्र अन्तर्भवति। नाम औपश्लेषिक अधिकरणसप्तमी सा वर्तते इति। अतः औपश्लेषिकाधिकरणसप्तम्याः आश्रयणेन तत्र अयमर्थः स्वतः एव लभ्यते। नाम सामीप्य, औपश्लेषिकं नाम सामीप्यं, तत्र सामीप्यार्थः तत्र स्वतः एव गम्यते, यश्च सूत्रकारस्य संहितायामिति अधिकारबलात् विवक्षितः वर्तते इति भाष्यानुसारी सूत्रार्थः अपि अस्माभिः दृष्टः। यद्यपि सूत्रार्थः भिन्नरीत्या लब्धः स्यान्नाम, परन्तु उभयोः लक्ष्यं समानम् अस्ति। नाम तत्र संहितायाम् इति अधिकारे स्वीकृते यः सूत्रार्थः मूले अत्र प्रदर्शितः, तत्सूत्रार्थानुसारेण अपि च संहितायाम् इति अधिकारं विना एव तत्र औपश्लेषिकाधिकरणसप्तम्या यः सूत्रार्थः सम्पादितः, तस्य सूत्रार्थस्य च समानमेव कार्यं तत्र इकः स्थाने यण् भवति, अचिपरतः तत्रापि अव्यवहितस्य पूर्वस्य एव भवति इत्यादि यद् विहितं सः सर्वोऽपि अर्थः
अथवा लक्ष्य साधनं यद्वर्तते नाम उदाहरणानां साधनं यद्वर्तते तद् सूत्रार्थद्वयेनापि सिद्ध्यति नाम संहितायाम् इति अधिकारे स्वीकृते तत्र यः सूत्रार्थः क्रियते तेनापि लक्ष्याणि सिद्ध्यन्ति सुद्युपास्यः अथवा दध्यत्र इत्यादीनि यानि लक्ष्याणि वर्तन्ते तेषां लक्ष्याणि नाम उदाहरणानि सिद्ध्यन्ति अपि च तन्न स्वीक्रियते यदि तर्हि अपि तत्र उदाहरणानि सिद्ध्यन्ति एव नाम प्रकारान्तरेण अपि यः सूत्रार्थः कृतः भाष्यानुसारी सूत्रार्थः तत्सूत्रार्थम् अपि पुरस्कृत्य अपेक्षितलाभः इष्टस्य लाभः भवत्येव इति तत्र अस्माभिः पठितम् अपि च तत्र अन्ते उक्तं नाम गतपाठस्य अन्ते अस्माभिः ज्ञातं नाम अव्यवहितोच्चारिते इति अव्यवहितविशेषणम् अपि तत्र उच्चारिते न देयं नाम उच्चारिते सति तद् विशेषणं न देयम् अथवा उच्चारितपदाय तद् विशेषणस्य अपेक्षा नास्ति कुतः तादृशस्यापि अर्थलाभः सामीपिकाधिकरणसप्तम्या एव भवति इति एतावत्पर्यन्तम् अस्माभिः गते पाठे श्रुतं ततः अग्रे इदानीम् अस्माभिः पठनीयं वर्तते तत्र अच्सन्धिप्रकरणस्य द्वितीयः पाठः अधुना आरब्धः भवति तत्र अग्रे गच्छामः अन्तिमा पङ्क्तिः या अधुनैव अस्माभिः श्रुता ततः अग्रे किं कथयति इति सामीप्यस्य च तत्र कालतः वर्णतश्च व्यवधानाभावात्मकत्वात् इति नाम अव्यवहित गतपङ्क्तौ किमुक्तं नाम अव्यवहितस्य नाम तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यत्र यः सूत्रार्थः क्रियते नाम अव्यवहितस्य पूर्वस्य ज्ञेयम् इति तादृशं न कर्तव्यं नाम तादृशं विशेषणं तादृशस्य विशेषणस्य दानस्य अपेक्षा एव नास्ति इति कुतः सामीप्यस्य च तत्र नाम सामीप्यं यद् वर्तते तत् कदा भवति तत्र कालतः वर्णतश्च व्यवधानाभावात्मकत्वात् नाम कालतः वर्णतः च सामीप्यं तत्र व्यवधानस्य अभावे सत्येव भवति नाम अव्यवहितत्वे सत्येव भवति सः विषयः स्पष्टः एव अस्ति अन्यथा सामीप्यमेव न सम्भवति वर्णगतः यदि सामीप्यः कर्तव्यः तर्हि तत्र तदेव मध्यवर्णान्तरस्य अपेक्षा नास्ति अथवा कस्यचित् कालस्य यद् पूर्वमुक्तं नाम अर्धमात्रातः अधिकः कालः तत्र मध्ये न भवेत् इति तत् कालस्य अपेक्षा एव न भवति कालेन यदि व्यवधानं कृतं मध्ये तर्हि तत्र सामीप्यं नास्ति इत्येव अर्थः अथवा अव्यवहितत्वं नास्ति इत्येव अर्थः अपि च वर्णान्तरेण मध्ये यदि व्यवधानं कृतं तर्हि तत्र सामीप्यं नास्ति अथवा अव्यवहितत्वं नास्ति इत्यर्थः व्यवहितत्वमेव वर्तते तत्र सामीप्यञ्च अर्थः सामीप्याख्यश्च यः अर्थः सः तु संहितायाम् इति विनापि लभ्यते इति उक्तमेव एवं किल एवञ्च तत्र अग्रे कथयति एवञ्च तत्र नैरन्तर्यार्थं निर्ग्रहणं न कर्तव्यम् इति नाम निर्दिष्टे इत्यत्र नैरन्तर्यार्थं यद् निर्ग्रहणं कृतं वर्तते नैरन्तर्यं नाम तदेव अव्यवधानार्थम् अव्यवधानमेव अत्र नैरन्तर्यशब्देन गृहीतं तदर्थं निर्ग्रहणं कर्तव्यं न कृतं क्व तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यत्र निर्ग्रहणस्य कर्तव्यस्य अपेक्षा नास्ति येन तत्र अव्यवहितार्थः भवद्भिः उच्यते इति इत्यपि तत्र प्रत्याख्यातं नाम निर्दिष्टे इत्यपि नापेक्षितम् इत्यपि तत्र प्रत्याख्यातम् अस्माभिः पूर्वं पठितं किल यत् संहितायाम् इति अधिकारः तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यत्र निर्दिष्टे इति ग्रहणञ्च इको यणचि इति सूत्रे नाम भाष्ये प्रत्याख्यातं वर्तते तत् इको यणचि इति सूत्रे वयं ज्ञास्यामः तत्र पठिष्यामः अतः पूर्वं यद् व्याख्यात्रा गतप्रकरणे उक्तं तद् अधुना आगत्य अत्र स्पष्टीकुर्वन् अस्ति भाष्यप्रामाण्यम् आदाय समीचीनं कथयति इदञ्च स्नुक्रमोः इति सूत्रे तत्र च दीयते इति सूत्रे स्नुक्रमोरनात्मने पदमनित्यम् इति एकं सूत्रं सम्यक् स्मृतं वा मया अथवा कथं तत् सूत्रं सकृद् वदामि दृष्ट्वा सत्यं स्नुक्रमोरनात्मने पदनिमित्ते इति अस्ति एकं सूत्रं ततश्च तत्र च दीयते कार्यं भववत् इति तत् सूत्रं वर्तते
इति सूत्रद्वयं किं कथयति इदं च स्नुक्रमोः इति सूत्रे अपि च तत्र च दीयते कार्यं भववत् इति सूत्रे च कैयटे स्पष्टं नाम एतत् कैयटे अपि उक्तं नाम कैयटः यः व्याख्याता वर्तते कस्य महाभाष्यग्रन्थस्य अतः तत्रापि अयं विषयः स्पष्टः वर्तते इत्यर्थः समीचीनं परन्तु अयं सर्वोऽपि विषयः कदा अवगतः स्यात् यदा अस्माभिः अधिकरणस्य त्रयः भेदाः स्पष्टतया ज्ञाताः अथवा श्रुताः स्युः ते के तदेव औपश्लेषिकम् अधिकरणं तत्र अभिव्यापकम् अधिकरणं वैषयिकञ्च अधिकरणम् अतः तद्विषये वयं वक्ष्यामः तद् कथयन्नस्ति अग्रे पङ्क्तौ किम् अधिकरणत्रैविध्यं तु कारकाधिकारे आधारोऽधिकरणमित्यत्र स्पष्टीकरिष्यते तत्र नाम अत्रत्यस्य विषयस्य अवगमनाय सद्यः भवद्भिः इतोपि अन्तः धैर्यं स्थापनीयम् अधुना तु श्रुतं केवलं नाम औपश्लेषिकम् इत्यस्य सामीप्यम् इत्यादि अर्थः भवति परन्तु सः अर्थः कथं भवति इति एतदर्थं भवद्भिः इतोपि प्रतीक्षणीयं वर्तते इति अतः सम्यक् भवति यदि भवन्तः अधुनैव गत्वा तत्र आधारोऽधिकरणं कारकप्रकरणे यत् सूत्रं पठ्यते तत्र एकस्यां चिटिकायाम् अथवा लघुपुटं कर्तयित्वा तत्र पृष्ठे यदि स्थापयन्ति अथवा तत्रैव फुट्नोट् यदि कृत्वा लिखन्ति यद् अस्माभिः आधारोऽधिकरणमिति सूत्रम् अवगत्य पुनः एकवारम् इको यणचि इति सूत्रस्था व्याख्या द्रष्टव्या वर्तते तर्हि अधुना यदि भवद्भिः एतावता श्रवणेन तत्र 90% अवगतं यदि तर्हि तत्सूत्रं पठित्वा पुनः अत्रत्यम् एतत् पृष्ठं पठन्ति अथवा अत्र कृतं विचारं पुनः एकवारं पठन्ति यदि तर्हि 100% अत्र भवताम् अवगमनं भविष्यति 100% समीचीनम् अतः यदि तु पूर्वपरिचयः भवतां वर्तते परन्तु पूर्वपरिचयः यदि तु प्रथमतया भवन्तः एतां व्याख्यां पठन्तः सन्ति तर्हि तु पूर्णरूपेण परिचयः न स्यात् कुतः यतः तत्र उपश्लेषः इत्यस्य अपि तत्र अर्थभेदः उच्यते सामीप्यार्थः अपि तत्र भाष्यप्रामाण्यमादाय उच्यते तञ्च विचारं यावत्पर्यन्तं वयं पूर्णतया नावगमिष्यामः तावत्पर्यन्तम् अत्रत्यस्य विचारस्य स्पष्टतायै अपि अस्माकं कश्चन श्रमः वोढव्यः स्यात् अतः भवतु एतावत्पर्यन्तं यद् अस्माभिः श्रुतं वर्तते सः श्रुतः विषयः अपि बुद्धौ यथा श्रुतः अथवा यावत् अवगन्तुं शक्तः स्थापनीयः बुद्धौ परन्तु अवश्यम् एकवारं यदि भवन्तः इतोपि सम्यक् दृढां गतिम् इच्छन्ति शास्त्रे तर्हि अवश्यं तत्रत्यं विषयम् अवगत्य पुनः अत्र आगत्य शृण्वन्ति अथवा पठन्ति यदि तर्हि अवश्यं भवतां स्पष्टता भवति अतः यत्र यत्र अहम् एवं स्मारयन् भवामि भवतां कृते नाम अथवा वदन् भवामि नाम तत्र गत्वा किञ्चित् फुट्नोट् विलिख्य आगच्छन्तु अथवा तत्र किमपि एकस्मिन् पृष्ठे विलिख्य तत्र संस्थाप्य आगच्छन्तु तर्हि भवतां निश्चयेन शास्त्रगतपौर्वापर्यसम्बन्धस्थापने तत्र काचित् सरलता भवद्भिः अनुभविष्यते तया च शास्त्रं भवतां सुदृढं भविष्यति ते विचाराः पुनः विस्मृतिपथं न यास्यन्ति अपेक्षिते स्थले च झटित्येव स्फुरिष्यन्ति इति तत्र प्रयोजनं तावदेव भवतु एतावता तत्र सूत्रार्थविचारः एव प्रवृत्तः वर्तते नाम एवं रीत्या भाष्यानुसारी सूत्रार्थः एकः वर्तते सूत्राक्षरानुसारी कश्चन एकः अर्थः वर्तते संहितायाम् इति अधिकारम् आदाय तत्र द्वैविध्यं दृष्टं द्वैविध्यं श्रुतं परन्तु मूले यः सूत्रार्थः उक्तः तत्र तु अस्माभिः स्पष्टता कर्तव्या एव तत्र च स्पष्टता भवताम् अस्ति एव इति अहं भावयामि इकः स्थाने इति अर्थः षष्ठीस्थाने योग इत्यनेन लब्धः यण् स्यात् अचि नाम अचि परतः अव्यवहितस्य पूर्वस्य यण् स्यात् इत्यपि अत्र यः सन्निहितः अर्थः मध्ये वर्तते स च तस्मिन्निति निर्दिष्टे पूर्वस्य इति परिभाषया भवद्भिः ज्ञातः वर्तते स्पष्टीकृतः वर्तते संहितायाम् इति सूत्रकारोक्तदिशा यः अधिकारः अत्र वर्तते नाम संहितायां गम्यमानायाम् एव अयं यण् भवति अथवा इदं यणकार्यं भवति इत्यर्थः समीचीनम् इदानीम् अग्रे गच्छामः
सुधी इति मूले उक्तं किम् उक्तं सुधी उपास्यः इति स्थिते समीचीनम् इत्यस्य अग्रे समन्वयनं क्रियते किं क्रियते किमुच्यते तत् पश्यन्तु किं किं कथयति साधयति नाम आदौ सुधी उपास्यः इति उदाहरणं सुध्युपास्यः इति खलु साधनीयम् अस्ति अस्माभिः तत्र मूलतः प्रक्रियां दर्शयति अस्य शब्दस्य मूलतः प्रक्रिया नाम कथम् अयं शब्दः सिद्धः भवति इति मूलतः अस्माकं कृते सूचयति एवञ्च किं कथयति चेत् ध्यैचिन्तायाम् इति धातोः ध्यैचिन्तायाम् इति कश्चन धातुः कथयति ध्यायतेः सम्प्रसारणं च इति वार्तिकं किञ्चन अग्रे पठिष्यते वार्तिकमेव इति अहं चिन्तयामि सूत्रं तु नास्ति इति भाति ध्यायतेः नैव सूत्रं नास्ति वार्तिकमेव अस्ति सम्यक् भवतु यत्र तत् कृत्सु पठिष्यते कृदन्ते पठिष्यते तर्हि ध्यै इति धातुः ऐकारान्तः समीचीनं ध्यायतेः सम्प्रसारणं च इत्यनेन सूत्रेण कार्यद्वयं क्रियते क्विप् क्रियते अपि च ध्यै इति धातोः सम्प्रसारणमपि क्रियते सम्प्रसारणं कस्य भवति इति अस्माभिः श्रुतं पूर्वमपि यथा परिभाषाप्रकरणे अस्माभिः सम्प्रसारणसम्बन्धीनि बहूनि उदाहरणानि तत्र दृष्टानि विचारितानि बहूनि नाम कानिचन अस्तु का स्थितिः ध्यै क्विप् एवं किल किं किं कथयति अग्रे पश्यन्तु इति क्विपि यकारस्य सम्प्रसारणे इकारे पूर्वरूपे हलश्च इति दीर्घे धीशब्दः नाम धीशब्दः कथं सिद्ध्यति इति कथयति ध्यै क्विप् क्विपः सर्वलोपः एवं खलु ध्यायति इति धीः इति साध्यते अस्माभिः तर्हि ध्यै क्विप् क्विपः सर्वलोपः ककारस्य लषक्वतद्धिते इत्यनेन इतसंज्ञत्वात् लोपः पकारस्य हलन्त्यम् इत्यनेन इतसंज्ञत्वात् लोपः इकारस्यापि तत्र लोपः अनुनासिकत्वात् वा अथवा उच्चारणार्थकः तत्र इकारः वकारः यः वर्तते तस्य तु वेरप्रयुक्तस्य इत्यनेन लोपः भवति इकारः यः वर्तते क्विपि तस्य उच्चारणार्थकत्वं वर्तते वा अथवा अनुनासिकत्वं वर्तते वा इति तु अग्रिमप्रकरणेषु स्पष्टं भविष्यति भवतु आहत्य भवन्तः अवगच्छन्तु क्विपः अत्र किमपि नावशिष्यते क्विप् केन वार्तिकेन इति चेत् ध्यायतेः सम्प्रसारणं च इत्यनेन वार्तिकेन क्रियते अनेनैव वार्तिकेन तत्र यकारस्य सम्प्रसारणमपि क्रियते नाम ध्यै इत्यत्र यः य इति वर्णः वर्तते यण् इति वर्तते तस्य स्थाने इक् इति सम्प्रसारणं क्रियते इग्यणः सम्प्रसारणम् इति नियमात् तस्य स्थाने कः आगच्छति इ आगच्छति तर्हि का स्थितिः जायते ध इ ऐ इति तदनन्तरं पूर्वरूपं भवति सूत्रं किं सम्प्रसारणाच्च पूर्वपरयोः पूर्वरूपं भवति पूर्वं किम् इ परः कः ऐ अनयोः द्वयोः इ इत्येव सम्प्रसारण इत्येव रूपं भवति अथ धि इति लभ्यते ततः सूत्रमेकं पठिष्यते हलश्च तद्मूले व्याख्यात्रा एव उच्यमानं वर्तते हलश्च इत्यनेन सूत्रेण अस्य इ इत्यस्य स्थाने दीर्घः इ इति भवति अतः धी इति शब्दः सिद्धः भवति एवं खलु प्रथमाविभक्तेः एकवचने धीः इति प्रयोगः तत्र भवति तत्र अग्रे इतोपि समासक्रमः वर्तते सुष्ठु ध्यायन्तीति सुधियः अथवा सुष्ठु ध्यायतीति सुधीः तथा चेत् उपपदसमासः अत्र कर्तव्यः स्यात् एवं खलु सुष्ठु अर्थे सु इति शब्दः आदौ स्वीकर्तव्यः ततः ध्यै इति धातोः क्विपि सति या प्रक्रिया पूर्वमुक्ता सा सर्वापि प्रक्रिया तत्र अवगन्तव्या तथा सति सुधी इति मूलशब्दः भविष्यति अतः अग्रे किं सुष्ठु ध्यायन्ति इति सुधियः नाम सम्यक्तया चिन्तनं ये कुर्वन्ति ध्यै चिन्तायां
चिन्ता नाम चिन्तनं सम्यक्तया उत्तमतया स्थिरबुद्ध्या बकध्यानेन अथवा तत्र एकाग्रमनसा ये ध्यानं कुर्वन्ति ते भवन्ति के सुधियः। सुधीः सुधियौ सुधियः एवं रीत्या रूपाणि भवन्ति। एवं खलु। अथवा प्रकारान्तरेण अपि विग्रहं दर्शयति। सु अर्थात् शोभना, धीः येषां तेऽपि सुधीयः भवन्ति। एवमपि विग्रहः अत्र धीः नाम बुद्धिः, नाम शोभना बुद्धिः येषां ते सुधीयः भवन्ति इति। तत्र सुधीभिः उपास्यः इति विग्रहः भवति, इति लौकिकविग्रहः भवति। समासस्य कश्चन विग्रहक्रमः ज्ञातव्यः इति मया आरम्भादेव उच्यमानं वर्तते, अतः अत्रापि भवन्तः किञ्चित् विषयम् अवगच्छन्ति इति अहं विश्वसिमि। सुधीभिः उपास्यः इति विग्रहः भवति, लौकिकविग्रहः। अलौकिकविग्रहः कथं? सुधीभिस् उपास्य सु इति स्थिते समासप्रकरणे सूत्रं पठिष्यते। किं? कर्तृकरणे कृता बहुलम् इति, तेन सूत्रेण समासः। एवं किल। अतः सुधी उपास्य अनयोः समासः भवति इति। ततः अग्रे कथयति प्रातिपदिकसंज्ञा अपि भवति सुब्लुक्, सुको धातु प्रातिपदिकयोः इत्यनेन सुब्लुक् भवति। नाम सुधी इत्यस्मात् यः श्रूयते भिस् उपास्य इत्यस्मात् श्रूयते च यः सु तस्य लुक् भवति इति। ततः किं लभ्यते? का स्थितिः लभ्यते? सुधी उपास्य इति स्थिते ईकारस्य यकारः इत्यन्वयः इति उक्तं खलु। किं? सुधी उपास्यः इति स्थिते नाम इको यणचि इत्यनेन इकारस्य स्थाने यण नाम इ इत्यस्य स्थाने य इति भवति इति अन्वयः। कस्य? अस्य मूले उक्तस्य एतावतः वाक्यस्य। कस्य? सुधी उपास्यः इति स्थिते। सः यकारः तु अग्रिमया पङ्क्तया वक्ष्यते, नाम कथं सः यकारः लब्धः अस्ति इति। समीचीनम्। अग्रे कथयति प्रत्याहारेषु तद्वाच्यवाच्येषु लक्षणा नाध्यलो इति सूत्रे प्रपञ्चिता। एवं खलु। नाम प्रत्याहाराः ये सन्ति तद्वाच्याः के सन्ति? प्रत्याहारगतवर्णाः। तद्वाच्याः अपि के वर्तन्ते? तेषां सवर्णवर्णाः। अतः प्रत्याहारेषु तद्वाच्यवाच्येषु लक्षणा नाध्यलो इति सूत्रे प्रपञ्चिता। तत्र अस्माभिः विमर्शः कृतः आसीत् अस्मिन् विषये। यदि सः विमर्शः स्मृतिपथात् गतः तर्हि तत्र गत्वा एकवारं भवन्तः दृष्ट्वा आगन्तुं शक्नुवन्ति। नाध्यलो इति सूत्रे प्रपञ्चिता। तत्स्फोरणाय ईकारः उदाहृतः। नाम तत्स्फोरणाय एव अत्र दीर्घः ईकारः स्वीकृतः। नाम ग्रहणकशास्त्रेण तस्य सवर्णिनः गृह्यन्ते सत्यं, परन्तु तत्रापि लक्षणाकारिणी भूता भवति इति निरूढलक्षणमादाय तत्र कश्चन अर्थः स्वीकृतः वर्तते। नाम प्रत्याहाराः ये वर्तन्ते ते तद्वाच्यवाच्यानां ग्रहणं तत्र नाम तेषां तद्वाच्यवाच्यत्वं भवति इति तत्र लक्षणया स्वीक्रियते इति तत्र अस्माभिः कश्चन पक्षः उक्तः आसीत्, पठितः आसीत्। नाम तत्स्फोरणाय एव अत्र दीर्घः ईकारः स्वीकृतः वर्तते। नाम इक इत्यत्र विद्यमानेन ह्रस्व इकारेण दीर्घस्य ईकारस्यापि ग्रहणं भवति इत्यर्थः। तच्च लक्षणाधीनः सः विषयः कश्चन भवति इति। यद्यपि ग्रहणकशास्त्रम् अस्ति एव, परन्तु ग्रहणकशास्त्रस्य प्रवृत्त्यर्थमपि तत्र लक्षणया तत्र नाम तद्वाच्यवाच्यानां नाम प्रत्याहारवाच्यवाच्यानां ग्रहणाय तत्र लक्षणापक्षः अपि कश्चन आश्रितः वर्तते। तस्य च विस्तारः प्रौढमनोरमा-ग्रन्थे वर्तते इत्यपि पूर्वम् अस्माभिः उक्तम् आसीत्। सद्यः अत्र तु भवन्तः अस्याः पङ्क्तेः एतमाशयम् अवगच्छन्तु। नाम इक् इति प्रत्याहारे इकारेण दीर्घस्य अपि ईकारस्य ग्रहणं भवति इति एतदर्थम् इति एतस्य विषयस्य स्फोरणाय प्रकृते दीर्घ ईकारयुक्तम् उदाहरणं सुधी उपास्य इति स्वीकृतम् इत्यर्थः। समीचीनम्। अस्तु, अग्रे गच्छामः। किं कथयति? ननु ईकारस्य वरलाः कुतः न स्युः इत्युच्यते।
एवं किल, यद्यपि अयं विचारः अस्माभिः पूर्वं विचारितः वर्तते, तस्यैव अत्र स्मारणं क्रियते। नाम ईकारस्य स्थाने वरलाः कुतः न स्युः, यकारः एव कुतः, एवं किल। कुतः? यण्त्व अविशेषात् इत्यतः आह। नाम इकः स्थाने यण् इत्युक्तं खलु। इक् कः? सुधिः इत्यत्र विद्यमानः ईकारः, तस्य स्थाने यण् भवति इत्युच्यते किल। अतः यथा यण्त्वम् अकारे वर्तते तद्वदेव यण्त्वं वकारे अपि वर्तते, तदेव यण्त्वं रेफे अपि वर्तते, तदेव यण्त्वं लकारे अपि अस्ति एव खलु, वा न वा? अतः एव उक्तवान् किं, यण्त्व अविशेषात् इति। नाम समानरूपेणैव यण्त्वधर्मः सर्वत्र वर्तते खलु। तत्र विशेषः नाम यकारे यण्त्वे नाम यकारे भिन्नम् एव यण्त्वम् अस्ति इति नास्ति खलु। अथवा वकारे यकारापेक्षया भिन्नं यण्त्वम् अस्ति, रेफे भिन्नं यण्त्वम् अस्ति, लकारे भिन्नं यण्त्वम् अस्ति इति नास्ति खलु। नाम विशेषः यः कोऽपि नास्ति, अत्र सर्वेषामपि यण्त्वम् अस्ति इत्यतः आह। किमाह? स्थानत आन्तर्यादिति। मूले पश्यन्तु, स्थानतः आन्तर्यात् नाम सादृश्यात् ईकारस्य यकारः इति। स्थानेन्तरतमः इति परिभाषा पठिता किल, तदेव। तत्रापि यद्यपि इदं साधितं, परन्तु यथाक्रमम् अधुना अत्र सर्वम् उच्यमानं वर्तते। नाम परिभाषायाः विनियोगः अत्र अस्ति इत्यर्थः, एवं खलु। अतः तदेव उक्तं। नाम स्थानतः आन्तर्यादिति किमुक्तम् अग्रे, तालुस्थानकत्वसाम्यात् ईकारस्य स्थाने स्थानेन्तरतमः इति यकारः एव भवति, न तु वरलाः भिन्नस्थानकत्वात् इत्यर्थः। नाम वरलानां स्थानभेदः अस्ति खलु। इकारः तालुस्थानीयः, अतः तस्य स्थाने तालुस्थानीयः यवर्णः एव भवति। तस्य स्थाने दन्तोष्ठस्थानीयः वकारः भवितुं नार्हति, मूर्धस्थानीयः रेफः भवितुं नार्हति, दन्तस्थानीयः लकारः च भवितुं नार्हति इति एषा व्यवस्था अस्माभिः पूर्वमेव स्थानेन्तरतमः इति परिभाषापठनवेलायां ज्ञाता एव। अतः स्थानेन्तरतमः इत्यनेन अत्र एषा व्यवस्था अवगन्तव्या। समीचीनम्। अग्रे कथयति, अत एव यथासङ्ख्यमनुदेशः समानाम् इति सूत्रे भाष्यं किमिह उदाहरणम् इति। इतः परम् एतावत्पर्यन्तम् अस्माभिः ईकारस्य स्थाने यकारः भवति इति विषयः मूलानुसारं पठितः, ज्ञातश्च। मूलस्य अवगमनाय एतावानेव विशेषः वर्तते, एवं खलु। नाम ईकारस्य स्थाने य इति भवति, ततः परं सूध य इति स्थिते इति इत्यतः अग्रे वक्ष्यते प्रक्रिया। परन्तु इतः अग्रे यः विचारः जायमानः वर्तते, सः विचारः कथम् इति चेत् तस्य विषये अहम् आदौ एव कथयामि। इतः अग्रे इकारस्य स्थाने यण्, सः यणि अपि यकारः आद्यः य इति वर्णः वर्तते। सः यकारः स्थानेन्तरतमः इति परिभाषाबलादपि सिद्ध्यति, अपि च यथासङ्ख्यमनुदेशसमानाम् इति परिभाषाबलादपि सिद्ध्यति। सापि काचित् परिभाषा एव अस्ति, अग्रे पठिष्यते इति उक्तं। तस्याः चर्चा तु गतप्रकरणे सम्पन्ना वर्तते। आद्यन्तौ टकितौ इत्यादिषु सा चर्चा प्रवृत्ता वर्तते। नाम यत्र यावन्तः आदेशाः, यावन्तः स्थानिनः अथवा यावन्तः तत्र विधेयाः, यावन्तश्च विधेयकाः वर्तन्ते, तत्र नाम समसम्बन्धः नाम समसङ्ख्यात्वं यत्र भवति, तत्र सः विधिः नाम समसम्बन्धी विधिः यथासङ्ख्यं बोध्यः, नाम सङ्ख्याम् अनतिक्रम्य एव बोध्यः सः विधिः इत्यर्थः तत्र भवति। एचोयवायावः इत्यादिषु अपि अस्माभिः तस्याः परिभाषायाः समन्वयनं कृतम्। आद्यन्तौ टकितौ इत्यत्रापि समन्वयनं कृतम्। अत्रापि तादृशं समन्वयनम् अस्ति एव तस्याः परिभाषायाः। कथं समन्वयनम् अस्ति? नाम इकः चत्वारः,
यणः अपि चत्वारः। तर्हि स्थानिनः अत्र चतुस्सङ्ख्याकाः। यणः इति आदेशाः ये वर्तन्ते तेपि चतुस्सङ्ख्याकाः। अतः यथासङ्ख्यमनुदेशसमानाम् इत्यनेन अपि तत्र इकारस्य स्थाने यकारः आगच्छति। इकि प्रथमः कः? इकि प्रथमः इ। यणि प्रथमः कः? य। अतः प्रथमस्य स्थाने प्रथमः। एवमेव तत्र द्वितीयस्य वकारस्य स्थाने द्वितीयः उकारः, तृतीयस्य रेफस्य स्थाने तृतीयः नैव द्वितीयस्य उकारस्य स्थाने इकि द्वितीयः कः वर्तते? उकारः। तस्य उकारस्य स्थाने द्वितीयः वकारः। ऋ वर्णस्य स्थाने तृतीयस्य स्थाने तृतीयः रेफः। एवमेव चतुर्थस्य लृ वर्णस्य स्थाने चतुर्थः लकारः इति यथासङ्ख्यपरिभाषया अपि अत्र इकारस्य स्थाने यण् सिद्ध्यति। अतः इतः परं वयं यं विचारम् अग्रे द्रक्ष्यामः सः विचारः, तस्मिन् विचारे नाम कः विचारः अग्रे उच्यमानः वर्तते इति चेत् स्थानेन्तरतमः इत्यनेन अपि इकारस्य स्थाने यकारः सिद्ध्यति अत्र। अपि च यथासङ्ख्यमनुदेशसमानाम् इति अनया परिभाषया अपि इकारस्य स्थाने यकारः सिद्ध्यति इति पक्षद्वयस्य अत्र चर्चा कर्तव्या अस्ति। एकः पक्षः तु सिद्धः स्थानेन्तरतमः इति। समीचीनम्। आं तर्हि स्थानेन्तरतमः इत्यनेनैव सिद्धे यथासङ्ख्यमनुदेशसमानाम् इति किमर्थम् इति जिज्ञासा स्यात् भवतां बुद्धौ। अथवा यथासङ्ख्यमनुदेशसमानाम् इत्यनेनैव सिद्धे स्थानेन्तरतमः इति किमर्थम् इति चेत् अनयोः द्वयोः अपि नियमयोः एकत्रैव प्रवृत्तिः न भवति। एवं किल? इको यणचि तत्र शुद्ध्युपास्यः अथवा दध्यत्र इत्यत्र इकारस्य यण् इति यकारः एव भवतु। एतदर्थं नाम यकारमेव कर्तुम् अनयोः द्वयोः प्रवृत्तिः नास्ति। एतेषाम् अन्यत्रापि कार्यं वर्तते। यत्र यणप्रसङ्गः नास्ति तत्रापि एतेषां कार्यं वर्तते। चेता स्तोता इत्यादिषु तत्र स्थानेन्तरतमः इति अपेक्षितम्। अथवा अन्यत्रापि तत्र चतुर्विधम् आन्तर्यं वर्तते। तत्सर्वम् अस्माभिः विशालं क्षेत्रं स्थानेन्तरतमः इत्यस्य दृष्टमेव। एवं किल? अतः तत्रापि स्थानेन्तरतमः इति अपेक्षितं, परन्तु अत्रापि तेन व्यवस्था क्रियमाणा वर्तते। एवमेव यथासङ्ख्यमनुदेशसमानाम् इत्यनेन तत्र यथासङ्ख्यविधिद्वारा अत्र इकारस्य स्थाने यकारः अत्रैव क्रियते, अत्रैव तस्य उपयोगः इति नास्ति। कुतः? एचोयवायावः अथवा आद्यन्तौटकितौ इत्यादिषु अपि तस्य स्थानं, तस्य प्रयोजनं वर्तते एव। अतः परन्तु प्रकृते उभयोः अपि प्राप्तिः भवति। अतः उभाभ्यामपि अत्र व्यवस्था कर्तुं शक्यते। वयं यां कामपि व्यवस्थाम् आदाय तत्र नाम इकारस्य स्थाने यकारं कर्तुं शक्नुमः। अतः तादृशव्यवस्था द्वयस्य विषये अत्र अग्रे चर्चा वर्तते। एका व्यवस्था तु चर्चिता एव, अपरस्याः विषये अग्रे वक्ष्यते। अतः इतः अग्रे नाम यः विचारः अग्रे क्रियमाणः वर्तते सः मया सरलैः वचोभिः भवतां पुरतः आदौ एव उपस्थापितः वर्तते। इदानीम् इतः परं किञ्चित् उदग्रन्थस्थान् विषयान् अथवा अनन्तरं पठिष्यमाणान् विषयान् आदाय व्याख्याता एतं विचारम् उपस्थापयन् अस्ति। अतः भवन्तः सावधानं शृण्वन्तु, यावत् शक्यम् अवधारयन्तु। यः विषयः अत्र सद्यः स्फुटः न भवति अग्रे स्पष्टः भविष्यति, अथवा अमुकग्रन्थे तत्र स्पष्टः भवितुम् अर्हति, तस्य विषये अहं तत्तत्पङ्क्तौ एव निर्देशं भवतां कृते करिष्यामि। अग्रे चर्चा का क्रियमाणा वर्तते सा तु मया भवतां सविधे समासेन अत्र संक्षेपेण उक्ता एव वर्तते। तथापि अग्रे अवश्यं व्याख्यायाः मूलम् अस्माभिः द्रष्टव्यं, श्रोतव्यं, तस्य अवधारणार्थं च यत्नः कर्तव्यः। कुतः? यतः अग्रे निश्चयेन तत् प्रयोजनाय क्वचित् भवत्येव। भवतु। प्रकृतमनुस्मरामः। किं कथयति? अतः एव इत्यतः पश्यन्तु। अतः एव यथासङ्ख्यमनुदेशसमानाम् इति सूत्रे भाष्यं तत्र भाष्ये उच्यते। क्व? यथासङ्ख्यमनुदेशसमानाम् इत्यत्र एव किमुच्यते? किमिहोदाहरणं नाम अत्र किम् उदाहरणं भवति कथयति। तत्र भाष्यकारः इको यणचि दध्यत्र मध्वत्र इति उक्त्वा अग्रे कथयति नैतदस्ति, इदन्नास्ति, कुतः नास्ति कथयति। भाष्यकारस्य शैली भवति सा। भाष्यकारः
भवन्तः यदि जीवने कदाचित् भाष्यं पठिष्यन्ति, यद्यपि मया पूर्वमपि उक्तं वर्तते, अधुनापि कथयन्नस्मि, मध्ये मध्ये वदन् च भविष्यामि। कौमुदीग्रन्थस्य अध्ययनानन्तरं, यद्यपि मम तु कौमुद्या सह काशिकायाः अपि अध्ययनं प्रचलति इत्येव भवन्तः तत्र अवगच्छन्तु। यद्यपि एते विषयाः मया पूर्वं पाठिताः सन्ति छात्रेषु, पठिताः च वर्तन्ते, तथापि एकवारं व्याख्यायाः अपि पङ्क्तिशः अध्ययनं कर्तव्यमिति कृत्वा प्रवृत्तः। अन्येषामपि तेन लाभः भवतु वा न वा भवतु, मम तु लाभः अस्ति, सर्वादौ तु इदम् अस्ति। अस्तु, तदनन्तरं अग्रिमे उपक्रमे वयं भाष्यं गृहीष्यामः। भाष्यस्य मम अस्ति चिन्तनम्, आरम्भात् कैयट् पूर्वकम्, अपेक्षायां सत्यां नागेशः अपि द्रष्टव्यः, परन्तु कैयटपूर्वकं, कैयटव्याख्यापूर्वकं महाभाष्यग्रन्थः आरम्भात् अध्येतव्यः वर्तते। यद्यपि तत्रापि मूलस्य गुरुमुखात् श्रवणं कृतं वर्तते, किञ्चित् कैयट् व्याख्यानमादाय अपि श्रवणं कृतं वर्तते, परन्तु एवं रीत्या क्रमशः स्वयमपि तत्र स्वाध्यायः कर्तव्यः अस्ति इति अग्रिमं लक्ष्यं वर्तते। कौमुदीकाशिकाञ्च समाप्य, कौमुद्याः समापनसमये मम तु काशिका अपि समाप्ता भवति, यतः युगपत् अहं द्वयोः अपि अवलोकनं कुर्वन् अस्मि इति भवतु। यतः मम उद्देश्यमत्र तुलनात्मकमध्ययनम् अपि अस्ति इति मया पूर्वमपि उक्तमेव। कुतः अयं विचारः उपस्थापितः नाम, भाष्यपङ्क्तिः पुरतः आगता, अतः भाष्ये मया उक्तमेव अतीव सरला शैली भवति। लघुनि लघुनि वाक्यानि, तादृशं वाक्यं दुर्लभमेव अस्ति यस्मिन् 5तः ऊर्ध्वं पदानि स्युः। पदात्मकानि वाक्यानि तु अतीव न्यूनानि वर्तन्ते। अस्तु, प्रकृतमनुसरामः। किम् इहोदाहरणम्, इको यणचि इति भवति, इति उदाहरणं भवति इति। तत्रापि कानि उदाहरणानि दीयन्ते चेत् दध्यत्र, मध्वत्र, नैतदस्ति, नाम नैव इदम् उदाहरणं नास्ति इति कश्चन पक्षः उच्यते तत्र। कुतः? अग्रे कथ्यते स्थानेन्तरतमेन अपि एतत् सिद्धम् इति, नाम तेनापि इदं सिद्ध्यति खलु इत्युच्यते। स्थानेन्तरतमः इति सूत्र, अपि च स्थानेन्तरतमः इति सूत्रभाष्ये किमुक्तं? तत्र एवम् उक्तं। किमुक्तं पश्यन्तु। स्थानेन्तरतमः इति सूत्रभाष्ये तु किमुक्तं पश्यन्तु। किम् इहोदाहरणम्, इको यणचि, दध्यत्र, मध्वत्र, पुनः तत्र निषेधः कृतः, नैतदस्ति, कुतः नास्ति, सङ्ख्यातानुदेशेनाप्येतत् सिद्धं, नाम यथा सङ्ख्यमनुदेशः समानाम् इत्यनेनापि इदं सिद्धम् इत्युक्तं। तस्य अर्थः कः? नाम यथा सङ्ख्यसूत्रेण इत्यर्थः। नाम उभयत्रापि एतादृशवचनेन ज्ञायते, नाम उभाभ्यां सिद्ध्यति इदम् इत्यर्थः। अतः भाष्यकारस्य सा शैली भवति, तदुत्तरवर्तिभिः कैयटादिभिः भाष्यस्य अस्माकं कृते स्वारस्यं बोध्यते इत्यर्थः भवतु। तर्हि यदि एतेनापि न सिद्धं तेनापि न सिद्धं, तर्हि भाष्यकारस्य अभिप्रायः कः? नाम उभाभ्यां सिद्ध्यति इत्यर्थः। अस्तु, अग्रे इदानीम् अत्र केचन विषयाः उच्यमानाः वर्तन्ते, तेऽपि श्रोतव्याः। नन्विह यणुशब्देन निरनुनासिकाः यवलाः रेफश्चेति 4 गृह्यन्ते वा न वा? यणशब्देन यण इति वर्तते। निरनुनासिकाः यवलाः 3 ये निरनुनासिकाः वर्तन्ते, यवल इति एते। अपि च किमुक्तं? रेफश्च, नाम एते 4 गृह्यन्ते। अग्रे कथयति यणः भाव्यमानतया तेन सवर्णानां ग्रहणाभावात् इति। भाव्यमानानां सवर्णानां ग्रहणं न इति काचित् परिभाषा एव वर्तते। तत्र भवन्तः एतां परिभाषेन्द्रशेखरे द्रष्टुं शक्नुवन्ति। तत्र 9दशी परिभाषा एषा भवति परिभाषेन्द्रशेखरग्रन्थे, नागेशभट्टेन विरचिते ग्रन्थे। तत्र किमुच्यते? ननु त्यदादिनामः इत्यादीना इदमः इत्यादौ अनुनासिकः स्यात् इत्यतः तत्र उच्यते भाव्यमानानां सवर्णानां ग्रहणं न इति। भाव्यमानेन सवर्णानां ग्रहणं न। भाव्यमानं यद्भवति, भाव्यमानं नाम विधीयमानं यद्भवति। अतः तस्याः परिभाषायाः विषये अत्र कथयन्नस्ति। अतः अस्याः पङ्क्तेः यदि स्वारस्यं यदि अवगन्तव्यं, कस्याः? यणः भाव्यमानतया तेन सवर्णानां ग्रहणाभावात्
यदि एषा पङ्क्तिः अवगन्तव्या तर्हि भवद्भिः परिभाषेन्दुशेखरम् उद्घाट्य एकवारं तत्र भाव्यमानेन सवर्णानां ग्रहणं न इति परिभाषायाः या अवतरणिका तत्र उक्ता तस्याः अवतरणिकां पठित्वा किञ्चित् तस्याः परिभाषायाः सामान्येन अर्थः तत्र अवगन्तव्यः। ततः परम् एषा पङ्क्तिः स्पष्टा भविष्यति। कौमुदीक्रमेण तु सा परिभाषा अग्रे उच्येत। तर्हि यत्र यत्र वक्ष्यते तत्र वयं तां परिभाषां द्रक्ष्यामः। भवतु नाम एवञ्च अर्थः कः भाव्यमानेन सवर्णानां ग्रहणं न इति चेत् विधीयमानेन नाम सूत्रेण यत्र विधानं क्रियमाणं भवति सवर्णानां ग्रहणं न भवति इति। नाम अत्र यवलाः ये वर्तन्ते रेफश्च यः वर्तते क्व यणि तेन चत्वारः गृह्यन्ते इति कश्चन विचारः। कुतः? यतः यणः भाव्यमानतया नाम विधीयमानतया विधीयते। यण केन विधीयते? इको यणचि इत्यनेन विधीयते। विधीयमानतया तेन सवर्णानां ग्रहणं न भवति। तत्र यणां सवर्णवर्णाः के वर्तन्ते इति चेत् यणि त्रयः ये वर्तन्ते के यवलाः तेषाम् इतोपि सवर्णवर्णाः वर्तन्ते एव किल। के? अनुनासिकाः। अत्र तु निरनुनासिकाः श्रूयन्ते परन्तु अनुनासिकाः अपि एतेषाम् अनुनासिकत्वेन अपि एतेषां भेदः वर्तते खलु। अत एव संज्ञाप्रकरणे अस्माभिः पठितं तत्र यवलाः द्विधाः तेन द्वयोः तत्र संज्ञाः नाम बोधकाः एते यवलाः भवन्ति इति। अतः विधीयमानतया नाम तत्र भाव्यमानेन सवर्णानां ग्रहणं न इति परिभाषया विधीयमानतया तेन सवर्णानां ग्रहणाभावात् नाम तेषां सवर्णानां ग्रहणं न भवति इति कृत्वा तत्र नाम एतेषां चतुर्णां नाम चत्वारः एव वर्णाः यणि वर्तन्ते इति उच्यते। समीचीनम्। अग्रे उच्यते नाम इति कश्चन विचारः उपस्थापितः। अस्य विचारस्य उपस्थापनस्य प्रयोजनं किं तत्तु अग्रे श्रुत्वा पठित्वा वा ज्ञास्यते। अग्रे उच्यते किम् उच्यते? गुणानाम् अभेदकत्वे अपि। इदानीम् अत्र पुनः एका काचित् परिभाषा वर्तते। सा परिभाषा कथं भवति इति चेत् तदेव परिभाषेन्दुशेखरे एव भवन्तः तत्र शास्त्रशेषप्रकरणे तत्र अष्टोत्तरशततमीं परिभाषां यदि पश्यन्ति सा परिभाषा एवं भवति। अभेदकाः गुणाः इत्येवं रीत्या सा परिभाषा भवति। तस्याः परिभाषायाः अर्थः कः? गुणाः गुणशब्देन किं गृह्यते नाम उदात्तत्व अनुदात्तत्वादयः ये वर्तन्ते ते गुणाः। तत्र अनुनासिकस्यापि अन्तर्भावः भवति अथवा अनुदात्तादुना तत्र आदिशब्देन तत्र अन्येषामपि ग्रहणं भवति इति। नाम उदात्तत्व अनुदात्तत्वादयः ये स्वरधर्माः वर्तन्ते ते तत्र गुणशब्देन विवक्षिताः वर्तन्ते तस्यां परिभाषायां। तत्र गुणशब्देन अदेङ्गुणः इति गुणः न विवक्षितः। भिन्नभिन्नस्थले एकस्मिन्नेव शास्त्रे अपि भिन्नभिन्नस्थले तत्तच्छब्दस्य भिन्नः भिन्नः अर्थः भवति। यथा स्थानेन्तरतमः इत्यत्र चतुर्विधम् आन्तर्यं यद् पठितम् अस्माभिः स्थानान्तर तत्र स्थानार्थगुणप्रमाणतः आन्तर्यं भवति इति। तत्र गुणशब्देन अस्माभिः बाह्यप्रयत्नाः एव गृहीताः एवं खलु। अतः अत्र गुणशब्देन उदात्तत्वानुदात्तादयः तत्र स्वरधर्माः केचन गृह्यन्ते क्व अभेदकाः गुणाः। समीचीनं। तर्हि तत्र अभेदकाः गुणाः इति परिभाषा किं कथयति इति चेत् उदात्तत्वानुदात्तत्वादयः ये वर्तन्ते स्वरधर्माः नाम ये गुणपदवाच्याः वर्तन्ते अथवा गुणशब्दवाच्याः वर्तन्ते ते भेदकाः भवन्ति। अर्थात् ते भेदकाः न भवन्ति। अभेदकाः इत्युच्यते न भेदकाः अभेदकाः। तर्हि भेदकशब्दस्य अर्थः कः नाम स्वेतरगुणविशिष्टस्य व्यावर्तकाः न भवन्ति इति। एवं किल। तर्हि अत्र किं कथयति? अत्र पङ्क्तिं प्रति आगच्छन्तु। अस्याः अपि पङ्क्तेः यदि किञ्चित् स्वारस्यं ग्राह्यं तर्हि भवन्तः अवश्यं परिभाषेन्दुशेखरग्रन्थं पश्यन्तु। तत्र अभेदकाः गुणाः इत्यस्य या अवतरणिका उक्ता वर्तते ताम् अवतरणिकां पठित्वा किञ्चित् अभेदकाः गुणाः इत्यस्य परिभाषायाः चिन्तनं यदि कुर्वन्ति अवश्यम् अत्रत्यः विचारः स्पष्टः भविष्यति। विशेषेण तु सा परिभाषा यत्र चर्चयिष्यते तत्रैव विचारयिष्यते। भवतु नाम। तर्हि गुणानाम् अभेदकत्वे अपि यवलाः षट् रेफश्चेति सप्त गृह्यन्ते। नाम गुणाः ये वर्तन्ते गुणेषु
एते यवलाः अपि अन्तर्भवन्ति। कुतः? यतः ते अनुनासिकाः अपि वर्तन्ते। यद्यपि अनुनासिकत्वं सर्वथा तत्र स्वराणामेव धर्मः न, यवलानां केषाञ्चन व्यञ्जनानाम् अपि वर्तते। अतः यवलाः अपि व्यञ्जनेषु तत्र यवलाः इति व्यञ्जनरूपाः वर्णाः अपि तत्र अनुनासिककोटौ अन्तर्भवन्ति। अतः एव द्वयोः संज्ञा इति अस्माभिः पूर्वम् उक्तम्। अतः गुणानाम् अभेदकत्वे अपि, नाम गुणाः ये वर्तन्ते ते गुणपदवाच्याः सन्ति ये यवलाः इति अनुनासिकरूपाः अपि ये भवन्ति ते अभेदकत्वे अपि सन्ति, नाम निवर्तकाः न भवन्ति। नाम स्वसदृशस्य अथवा तत्र स्वसवर्णिनः अथवा स्वेतरगुणविशिष्टकस्य, एतेषां स्वेतरगुणविशिष्टकः कः? अनुनासिकानां निरनुनासिकाः स्वेतरगुणविशिष्टाः अत्र वर्तन्ते। नाम स्वस्मात् भिन्नाः ये वर्तन्ते तेषां निवर्तकाः न भवन्ति, नाम अभेदकाः नाम निवर्तकाः, तेषां व्यावर्तकाः न भवन्ति, तेषां निवर्तनं न कारयन्ति, अपि तु तेषां ग्रहणं कारयन्ति इत्यपि कश्चन पक्षः वर्तते इत्यर्थः। तस्याः परिभाषायाः प्रयोजनं तु अग्रे एव ज्ञास्यते। भाव्यमानेन सवर्णानां ग्रहणं न भवति इत्यस्याः परिभाषायाः प्रयोजनमपि अनुपदम् अग्रे शास्त्रे स्पष्टं भविष्यति। भवतु। एवं तर्हि किमुक्तं? गुणानाम् अभेदकत्वे अपि यवलाः षट् रेफश्च इति सप्त गृह्यन्ते। नाम यण् इत्यनेन सप्त भवन्ति। यदि यवल इति ये त्रयः वर्तन्ते तेषां तत्र निरनुनासिकस्य त्रयः भेदाः, अननुनासिकपक्षस्य च त्रयः भेदाः यदि गृह्यन्ते, कति जाताः? सप्त। क्षन्तव्यः, षट् जाताः, सप्तमः च रेफः, अतः सप्त गृह्यन्ते। समीचीनम्। अतः इदानीम् अभेदकाः गुणाः इति परिभाषाम् आदाय इको यणचि इत्यत्र इकः स्थाने यण् भवतु इति यण् यः उक्तः सः कतिविधः अथवा कति प्रकारकः इति चेत् सप्तप्रकारकः। कां परिभाषामादाय? तत्र अभेदकाः गुणाः इति परिभाषामादाय। तस्याः च मया अर्थः अत्र सामान्येन उक्तः वर्तते। अस्तु, अग्रे इक्शब्देन तु षट्षष्टिर्गृह्यते। पश्यन्तु, नाम तदेव अभेदकाः गुणाः इति आदाय इक्शब्देन षट्षष्टिः गृहीष्यन्ते। तत्र 66 भेदाः इक् शब्दस्य भविष्यन्ति। कथं? पश्यन्तु, इक् इत्यत्र कति वर्णाः वर्तन्ते? पश्यन्तु, इति चेत् इक् इत्यत्र इ उ ऋ लृ एते वर्णाः खलु भवन्ति। एवं वा न वा? तर्हि तत्र इकारस्य कति भेदाः? अस्माभिः इकारस्य 18 भेदाः गृह्यन्ते वा न वा? समीचीनम्। अग्रे द्वितीयः इक् कः वर्तते? उकारः। तस्य कति भेदाः? 18 भेदाः। कति जाताः? 63 भेदः सम्पन्नः। समीचीनम्। इदानीम् इ उ ऋ वर्णस्य कति भेदाः? 18 भेदाः। कति जाताः? 54 भेदाः। इदानीम् अग्रे अन्यः अपि वर्णः अस्ति। क्व? इकि। सः कः? लृवर्णः। लृवर्णस्य कति भेदाः भवन्ति? 12 भेदाः भवन्ति। कति जाताः? 66 भेदाः जाताः। एवं खलु। षट्षष्टिर्गृह्यते, नाम एवं रीत्या, नाम अभेदकाः गुणाः इति, नाम इकाम् अपि तत्तत्सवर्णिनां ग्रहणे सति तत्र षट्षष्टिर्भेदाः गृहीष्यन्ते। तर्हि एवं चेत् किं सम्पन्नम्? इकः तु वर्तन्ते 66, एवं खलु। यणः वर्तन्ते 7, यथासङ्ख्यत्वं नास्ति। यथासङ्ख्यमनुदेशसमानाम् इति नियमः तु क्व प्रवर्तते? यत्र आदेशः स्थानिनः अथवा आगमाः ते समानसङ्ख्याकाः यत्र भवन्ति। अतः तत्र तदेव अत्र उच्यते, नाम इक्शब्देन तु षट्षष्टिर्गृह्यते इति विषमसङ्ख्याकत्वात्, नाम विरुद्धसङ्ख्या अत्र लब्धा। 66 यत्र सन्ति, इकः 7 च ते वर्तन्ते, के? यणः। अतः विषमसङ्ख्याकत्वात् कथमिह यथासङ्ख्यसूत्रप्रवृत्तिः इति पूर्वपक्षिणा उच्यते। पूर्वमस्माभिः किम् उक्तं? नाम यथासङ्ख्यसूत्रद्वारा अपि अत्र ई स्थाने य भवितुमर्हति,
स्थानेन्तरतमः इति सूत्रद्वारा अपि ई स्थाने स्थानसाम्यात् य भवति इति उक्तं। परन्तु तत्र यथासङ्ख्यपक्षे पूर्वपक्षः उपस्थापितः वर्तते। भोः अत्र तु अभेदकाः गुणाः भवन्ति इति नियममादाय अत्र इकः अपि च यणः स्वेतरस्य नाम सवर्णिनः व्यावर्तकाः भवितुं नार्हन्ति, तेषां ग्राहकाः एव भवन्ति इति कृत्वा अत्र यथासङ्ख्यनियमः कथम् इति पूर्वपक्षिणा आक्षिप्यते। तस्य कृते उच्यते इति चेत् न इति यदि भवता शङ्क्यमानं वर्तते, शङ्का यदि क्रियमाणा वर्तते तर्हि न। कुतः न? यतः प्रतिपादनं तु इदमेव करिष्यते अस्माभिः यद् अत्र यथासङ्ख्यद्वारा अपि सम्भवति इति। तत्र युक्तिं दर्शयति। कां युक्तिं दर्शयति? इक्त्व यणत्वादिना इकि इक्त्वं वर्तते, यणि यणत्वं वर्तते। अतः इक्त्वं यणत्वं च पुरस्कृत्य नाम इक्त्वेन यणत्वेन आदिशब्देन तत्र अन्येपि ग्राह्याः। नाम इकि विद्यमानः सः वर्णः तत्तद्वत्वं ग्राह्यम् इत्यर्थः। अतः पश्यन्तु, पङ्क्तेः समन्वयनं पश्यन्तु। इक्त्वयणत्वादिना अनुगतीकृतानां समत्वात् इति। अननुगतं अनुगतं कृतं अनुगतीकृतम् अथवा अनुगतीकृताः के ते वर्णाः, अथवा इकि विद्यमानाः ते वर्णाः, अथवा यणि विद्यमानाः ते वर्णाः। नाम तत्र वर्णानां जातिविशेषः गृह्यते, व्यक्तिविशेषः न, जातिपक्षः अत्र गृह्यते, व्यक्तिपक्षः न गृह्यते। जातिपक्षमादाय इकः इक्वर्णेषु इक्त्वं पुरस्कृत्य यथा घटे घटत्वं भवति तद्वदत्र इकि इक्त्वम् आदाय तत्र चत्वारः एव वर्णाः ग्राह्याः। कुत्र? यणि। इकि अपि चत्वारः एव ग्राह्याः जातिपक्षे। यः अभेदकाः गुणाः इति तु यः पक्षः, सः पक्षः व्यक्तिपक्षे, एवं खलु। अतः अत्र नाम यथा घटे घटत्वं जातिः एवमेव इकि इक्त्वं जातिः। घटे घटत्वं यथा जातिः तथा यणि यणत्वं जातिः। तच्च यणि अपि तत्तत् वर्णे भिद्यते। इकारे इत्वम्, उकारे उत्वं, लुकारे लुत्वं, ऋकारे ऋत्वं, लुकारे लुत्वम्। एवं यणि अपि तान् जातिं पुरस्कृत्य तस्याः कश्चन एकः एव भेदः जातिं पुरस्कृत्य अस्माभिः स्वीक्रियते। यथा पृथिव्यां मानवः अस्ति, मानवः एकः एव वर्तते। अतः एवं रीत्या इक्त्वयणत्वादिना अनुगतीकृतानां समत्वात् नाम जातिपक्षम् आदाय तत्र ते अनुगतीक्रियन्ते। नाम तेषां तत्र एकत्वमेव स्वीक्रियते। नाम एकस्य इकः एकत्वमेव स्वीकरिष्यते तत्र। नाम तत्र तस्य अन्ये ये भेदाः वर्तन्ते ते इक्त्वे एव अनुगताः भविष्यन्ति। नाम इक्त्वजातौ एव तत्र अनुगताः भविष्यन्ति। तेषां पृथक्तया जातिपक्षे परिगणनं नैव भविष्यति इति अर्थः अत्र। अतः समत्वात् नाम तत्र समत्वं भवति इति। नाम अत्रापि चत्वारः भवन्ति, तत्रापि चत्वारः भवन्ति। अतः यद्भवता शङ्कितं तद् अस्तु व्यक्तिपक्षे तद्, परन्तु जातिपक्षे तु वयम् एवं रीत्यापि समन्वयनं कृत्वा तत्र यथासङ्ख्यमनुदेशसमानाम् इति परिभाषामादायापि समन्वयनं कर्तुं शक्नुमः इत्यर्थः। एवं किल। अग्रे उच्यते, अग्रे पुनः अत्र सन्ति पक्षाः विपक्षाश्च। किं कथयति? ननु ऋलुवर्णाभ्यां प्रत्येकं 30 उपस्थितौ। एवं खलु। ऋवर्णस्य 30 भेदाः पठिताः पूर्वं। कुतः? ऋलुवर्णयोर्मिथः सावर्ण्यं वाच्यं। लुवर्णस्यापि 30 भेदाः पठितं पूर्वं। ननु किम् उच्यते? ननु ऋलुवर्णाभ्यां प्रत्येकं 30 उपस्थितौ। नाम 30 उपस्थिता भवति तत्र। 30 उपस्थितिः 30 उपस्थितिः, तस्यां 30 उपस्थितौ लुवर्णानां रेफादेशस्य ऋवर्णानां लादेशस्य च प्रसङ्गः, लादेशस्य च प्रसङ्गे न प्रसङ्गः भवति इति कृत्वा न यथासङ्ख्यसूत्रेण निर्वाहः। पूर्वपक्षिणा अन्यः पक्षः कश्चन, अन्या काचित् समस्या उपस्थाप्यते। भोः ऋलुवर्णयो मिथ सावर्ण्यं वाच्यं, सावर्ण्यमुक्तं खलु,
अस्तु जातिपक्षः अपि स्वीक्रियतां चेदपि ऋवर्णे गृहीते लुवर्णस्य ग्रहणं भवति, लुवर्णे गृहीते ऋवर्णस्य ग्रहणं भवति वार्तिकसामर्थ्यात् इत्युच्यते। अतः प्रत्येकं त्रिंशदुपस्थितौ लुवर्णानां रेफादेशस्य, नाम यत्र लुवर्णचर्चा वर्तते तत्र रेफादेशः अपि प्राप्तः भविष्यति, रेफादेशस्य प्रसङ्गः तत्र भविष्यति। कुतः? सावर्ण्यवशात्। लाकृतिः इत्यत्र लु आकृति इत्यवस्थायां लु स्थाने तत्र रेफादेशः अपि स्यात्। कुतः? सावर्ण्यम् अस्ति खलु। एवमेव ऋवर्णानां लादेशस्य, धात्रंशः इत्यत्र ऋ धात्रंशः इति निर्मामः, तस्य स्थाने रेफादेशः भवति, परन्तु ऋवर्णस्य स्थाने तत्र लादेशः स्यात्। अतः लादेशस्य च प्रसङ्गः इति न यथासङ्ख्यसूत्रेण निर्वाहः, नाम यथासङ्ख्यसूत्रेण अत्र निर्वाहः तथापि न कर्तुं शक्यते इति चेत् शृणु। नाम तव यदि एतादृशी भ्रान्तिः जाता वर्तते तस्याः अपि भ्रान्तेः अत्र निवारणस्य उपायः अस्ति अस्माकं सविधे। सिद्धान्तः तु अयमेव यत् यथासङ्ख्यसूत्रेण अपि अत्र निर्वाहः भवितुम् अर्हति, स्थानेन्तरतमः इति परिभाषया अपि अत्र निर्वाहः भवितुम् अर्हति। परन्तु अपरः यः पक्षः भवता अत्र उपस्थापितः तस्मिन् पक्षे शृणु, समाधानं शृणु इति चेत् समाधानम् अग्रे उच्यते। ऋत्वावच्छिन्नस्य रेफः भवति, लुत्वावच्छिन्नस्य लकारः भवति इति यथासङ्ख्यसूत्रात् लभ्यते। नाम यथासङ्ख्यसूत्रात् अयमर्थः लप्स्यते। नाम ऋत्वावच्छिन्नस्य एव रेफः भविष्यति। समीचीनम्। एवं लुत्वावच्छिन्नस्य एव लकारः भवति इति, नाम यथासङ्ख्यसूत्रद्वारा एव तत्र अयमर्थः अस्माकं सविधे जातिपक्षे लप्स्यते। एवं जातिपक्षे ऋकारे स्वीकृते तत्र ऋकारस्य एव ग्रहणं कुर्मः, लुकारस्य ग्रहणं न करिष्यामः। लुकारे स्वीकृते लुकारस्य एव ग्रहणं करिष्यामः, ऋकारस्य ग्रहणं न करिष्यामः। अतः एतादृश ऋत्वाविच्छिन्नस्य नाम ऋत्वयुक्तस्य, यत्र ऋत्वं मात्रं वर्तते, लुत्वाविच्छिन्नस्य नाम लुत्वयुक्तस्य एव तत्र नाम ऋत्वाविच्छिन्नस्य रेफः भविष्यति, लुत्वाविच्छिन्नस्य लकारः भविष्यति इत्येषः अपि नियमः यथासङ्ख्यसूत्रादेव लभ्यते इत्यर्थः। अग्रे कथयति ऋत्वजातिश्च न लुवर्णेषु, तत्रैव जातिपक्षे एव आगच्छन्नस्ति। ऋत्वजातिश्च न लुवर्णेषु, लुत्वजातिश्च न ऋवर्णेषु, एवं खलु। सावर्ण्यं विहितं तत्तु क्वचित् कस्मिंश्चित् व्यक्तिपक्षे केषाञ्चन उदाहरणानां सिद्ध्यर्थं ऋलुवर्णयोः सावर्ण्यं विहितं, परन्तु जातिपक्षे तु तत्र ऋत्वं ऋत्वं लुत्वं लुत्वं। समीचीनम्। अतः ऋत्वजातिश्च न लुवर्णेषु, लुत्वजातिश्च न ऋवर्णेषु इति भवान् अवगच्छतु इति। अग्रे उच्यते ऋलुवर्णयोः सावर्ण्यविधिबलात् तु ऋत्वं लुकारे लुत्वं ऋकारे च आरोप्यते कार्यार्थं। तत्र नाम कार्यार्थं नाम अपेक्षित उदाहरणानां सिद्ध्यर्थं तानि च उदाहरणानि अग्रे ज्ञास्यन्ते अस्माभिः। होतृलुकारः इत्यत्र तस्य प्रयोजनं स्पष्टी भविष्यति। अतः ऋलुवर्णयोः सावर्ण्यविधिबलात् नाम तत् सावर्ण्यविधिम् आदाय खलु भवान् अत्र शङ्काम् उपस्थापयन् अस्ति, सावर्ण्यविधिम् आदाय खलु भवान् अत्र पूर्वपक्षम् उपस्थापयति, परन्तु तत्र एवम् अवगच्छतु। नाम तत्र सावर्ण्यविधिबलात् ऋत्वं लुकारे लुत्वं ऋकारे च आरोप्यते, अतिदिश्यते, तावदेव। कार्यार्थं नाम अपेक्षितस्थले तेषां प्रयोजनम् अपेक्षितम् अस्ति, अपेक्षितानां उदाहरणानां सिद्ध्यर्थम् इत्यर्थः। एवञ्च वास्तवं ऋत्वं लुत्वं च आदाय अत्र यथासङ्ख्यप्रवृत्तिर्निर्बाधा इति आस्तान् तावत्। नाम यद् वास्तवं ऋत्वं वर्तते, वास्तवं च लुत्वं यद् वर्तते तदेव आदाय अत्र यथासङ्ख्यसूत्रस्य प्रवृत्तिः भवत्येव इति आस्तां, नाम एवं रीत्या समाधानं स्वीकरोतु। अतः पूर्वपक्षिणः यत् पक्षद्वयमपि अत्र उपस्थापितं, कस्मिन् पक्षे नाम यथासङ्ख्यम् अनुदेशसमानम् इति सूत्रेण अत्र सन्नियमनं न कर्तुं शक्यते इति यत् पूर्वपक्षिणा यद् आक्षिप्तं तस्य उभयस्यापि पक्षस्य अत्र जातिपक्षमादाय यथासङ्ख्यमनुदेशसमानम् इत्यस्य सूत्रस्य प्रवृत्त्या समन्वयनं क्रियते इत्यर्थः।
समीचीनं। तर्हि पश्यन्तु बहुभिः विविधाः युक्तयः अत्र श्रुताः। तत्र बहुभिः बह्व्यः परिभाषाः, बहवः नियमाः अपि नूतनाः श्रुताः स्युः। येषाञ्च स्पष्टतां भवन्तः अग्रे प्राप्स्यन्ति। एवञ्च यद्यपि आहत्य अत्र सिद्धान्तः एषः एव अस्ति यत् स्थानेन्तरतमः इति सूत्रमादायापि ईकारस्य स्थाने यत्त्वं भवितुम् अर्हति। अपि च स्थाने क्षन्तव्यः तत्र यथासङ्ख्यमनुदेशसमानम् इति परिभाषामादायापि ई स्थाने य इति भवितुम् अर्हति इति एतावान् विचारः कश्चन एतावता अत्र विहितः। इतः परं वयं मूले उक्तं विषयम् अग्रे पठिष्यामः। सूधय्य उपास्यः इति यत् पठितं ततः अग्रे समन्वयनं करिष्यते। अस्तु, एतावान् विषयः अद्यतनपाठे पठितः। अस्य पाठस्य अत्रैव उपसंहरणं भवति। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अच्सन्धिप्रकरणस्य एषः द्वितीयः पाठः सम्पन्नः।